वयं पूर्वमेव वर्गीयव्यञ्जनवर्णानां विषये चर्चां कृतवन्तः। इदानीं वयम् अर्धस्वरवर्णानाम्, ऊष्मवर्णानाम्, अनुस्वारस्य, विसर्गस्य च विषये चर्चां करिष्यामः। अर्धस्वरवर्णेषु आदौ भवति य। एतत् दिक्सूचकं यन्त्रं भवति। अर्धस्वरवर्णेषु द्वितीयः भवति र। मन्दिरे भगवतः रथः तिष्ठति। तृतीयः अर्धस्वरवर्णः भवति ल। लवणं भोजने आवश्यकमस्ति। चतुर्षु अर्धस्वरेषु अन्तिम अर्धस्वरवर्णः भवति व। विशालः वटवृक्षः छायां ददाति। एतेषामुच्चारणम् ईषत् स्पष्टं भवति, यत् स्वरवर्णस्य सदृशम् इव श्रूयते। यदा सन्धिः भवति तदा इ, उ, ऋ, ऋ वर्णानां स्थाने य, व, र, ल इति आदेशाः भवन्ति। अतः अर्धस्वराः एव व्यवहारं कुर्वन्ति इति कारणात् एते अर्धस्वरवर्णाः इति कथ्यन्ते। चतुर्षु ऊष्मव्यञ्जनेषु प्रथमः भवति ष। शुकः हरितः भवति। द्वितीयः ऊष्मव्यञ्जनवर्णः भवति ष। षण्मुखः कार्तिकेयः मयूरस्य उपरि उपविशति। तत्र तृतीयः ऊष्मव्यञ्जनवर्णः भवति स। सरोवरे स्वच्छं जलं वर्तते। अन्तिमः ऊष्मव्यञ्जनवर्णः भवति ह। हंसः सरोवरे तरति। एतेषां वर्णानाम् उच्चारणसमये मुखात् उष्णवायुः निर्गच्छति। जिह्वा यदा उच्चारणस्थानस्य समीपम् आगच्छति तदा सङ्कुचितमार्गेण वायुः वेगेन बहिः आगच्छति, येन घर्षणं भवति। एतस्मात् घर्षणात् उष्णता उत्पद्यते। अतः एते ऊष्माणः इति उच्यन्ते। इदानीम् अनुस्वारः विसर्गः नाम्ना द्विविधयोः अयोग्वाहयोः विषये आलोचनां करिष्यामः। तत्र आदौ अनुस्वारः। पुस्तकं तत्र अस्ति। द्वितीयः अयोग्वाहः विसर्गः। गजः मन्दं मन्दं चलति। वस्तुतः स्वरस्य पश्चात् नासिकायाः साहाय्येन यस्य उच्चारणं भवति सः अनुस्वारः। एवं विसर्गस्य उच्चारणं किञ्चित् ह इति ध्वनिना सह भवति। एषः अपि स्वरस्य अनन्तरमेव प्रयुज्यते। Please do like, comment and share this video to help Sanskrit lovers.